गणेशपुराणं क्रीडाखण्ड अष्टपञ्चाशत्तमोऽध्यायः। नरान्तकेन कालपुरुषरूपधारणम्। कवच अर्धमार्गं गतो यावत् दर्शेणासौ नरान्तकः। तावदेव श्रुतं काशीराजपत्न्या धृतो नृपः। अत्यन्तं सा शोषोचाथ पौराये चावशेषिताः। आक्रन्दसु महानासीन् मत्स्यानां निर्जले यथा। अम्बासा पतिता भूमौ धृते भर्तरि वैरिभिः। मूर्छिता च विवर्णाभूत् रम्भावात हता यथा। सखिभिः सहितारोदीत् रुदति प्राब्रवीत् तदा। अम्बोवाच सिंहखेलो गजानीक हन्तायो रिपोमर्दनः। शृगालतुल्यदैत्येन सक्कतं विधृतो बलात्। क्व गतं मत्तमातङ्गसहस्रबलशालिनः। बलं भर्तुर्मदीयस्य दैत्यकोटिहरस्य। कथं रुष्टो महेशो मे कदा द्रक्ष्ये निजं पतिम्। कं देवं शरणं यामि यस्तं शीघ्रं विमोचयेत्। कश्यपस्यास्य बालस्य वराद्युद्धं कृतं वरम्। तद्धि सर्वं वृथा जातं राज्ञे मूढत्वमागतम्। यो बालवचनाच्छ्रेष्टैर्विरोधं कृतवान् वृथा। को जयेत्तं महादैत्यं भर्तृग्राहं नरान्तकम्। विना सर्वे कथं कल्पकालप्राप्तो हताशया। अहं च धरणी चापि कथं वैधव्यमागता। न तादृश क्वापि जातो करुणाब्धि शरण्यदः। मुनिरुवाच एवं तच्चोक्तमाकर्ण्य कश्यपस्यात्मजो बली। शब्देन महता गर्जन् ब्रह्माण्डस्फोटकारिणा। प्रतिशब्देन गगनं जगर्ज च दिशोऽपि च। चकम्पे धरणी सर्वा सपर्वतवनाकरा। पक्षिण पतितास्तेन मृता भ्रान्ता जनास्तदा। ततः सिद्धिं समालोक्य क्रोधव्याकुललोचनः। क्व गतासि महायुद्ध प्रसङ्गं प्राहतामिति। सा तदा शयमालक्ष्य चक्रे नानाविधां चमूं। विकरालमुखवीराः प्रादुरासन् सहस्रशः। हलदन्ता सर्पजिह्वा नरापर्वतमस्तकाः। दारितास्यास्तु भूगोलम् अकस्मात् ग्रसयिष्णवः। आस्यानलं विमुञ्चन्तः शतनेत्रा महाबलाः। येषां नासारन्ध्रगता न दृश्यन्ते महागजाः।
सूर्यचन्द्रमसौ येषां श्वासान्निपतितौ भुवि जटाभिः पृथिवी येषां सर्वा सम्मार्ज्यते भृशम् सहस्रयोजनहस्ता द्विगुणाश्च तदङ्घ्रयः तेषां तु नायकक्रूर विनायकसमीपतः आगतपरिपप्रच्छ किं कार्यं वद मे प्रभो देहि मे क्षुधितस्यादौ भक्ष्यं तृप्तिकरं प्रभो इत्युक्तवन्तं पुरुषम् उवाच स विनायकः भक्षयस्व महासेनां नरान्तकसुपालितां हत्वा तु तच्चिरो मह्यम् आनयस्व त्वरान्वितः तत्सैन्येन न तृप्तिश्चेत् दास्ये भक्ष्यान्तरं तव एवमाज्ञाम् अनुप्राप्य नत्वा तं कश्यपात्मजम् महाक्ष्वेडितशब्दं तु कृत्वा यातो नरान्तकम् तस्य श्वेडितशब्दस्येतादृग्रूपेण सैनिकाः नरान्तकोऽपि भीतस्ते दुद्रुवुस्ते दिशो दश हस्ते धृत्वा तु तान् सर्वान् मुखमध्ये समाक्षिपत् उद्दुधूलरजो भौमं न प्राज्ञायत किञ्चन अन्धकारे महाघोरे दीपिकाभिर्व्यलोकयन् तं दृष्ट्वा पुरुषं घोरं केचित् प्राणान् प्रजह्रिरे तांश्चापि जीवतः सर्वांस्त्वरया भक्षयत्यसौ नरान्तकस्तु दृष्ट्वैवं सर्वसैन्यविनाशनम् अतर्कयेत् स्वमनसा कृतान्तस्यान्तकोपरः आगतः किं मया कार्यं दृश्यते बलवाणयम् एवं वदन् ददर्शाथ सेनामर्धां तु भक्षिताम् प्रलयानलवच्चायम् पृत्तनामहरते बलात् निःशेषमेव कर्तामुम् अगस्त्य इव वारिधिम् दैत्यसेनाचरा सर्वे महाशब्दान् प्रचक्रिरे केचिच्च भक्षितास्तेन चूर्णितपादघाततः श्वासानिलाहता केचित् भीत्यैव मम्रिरे परस्परोपरि तदा वीरानि पतिता परे याहि वस्त्रातुं चुक्रुषुस्तं नरान्तकम् कराघातेन निहतान् भक्षयत्येष तत्क्षणात् असंख्यभक्षणादस्य न शान्तो झटराणलः अश्वारोहा गजारोहाः पदाता रथसादिनः भक्षिता निहतावाः गजाश्चानेकशो मुने एवं कोलाहलं श्रुत्वा सज्जं कृत्वा धनुर्बलात् धरण्यां जानुनि स्थाप्य शराणुभयतस्ततः आदाय धनुराकृष्य शरवृष्टिं तदाकरोत् ततोऽन्धकारमभवत्
झरवृष्टिकृतं पुनः पक्षिण पतिता भूमौ राज्ञो भृत्य अनेकशः स गीलयति पुरुषं बाणान् दैत्यसमीरितान् असङ्ख्यातशरास्तस्य रोमकूपेषु निर्गताः स्रवन्तो रुधिरं सर्वे न जानात्यनुवेदनां प्रादुश्चक्रे ततोऽस्त्राणि पौरुषेण नरान्तकः तान्यस्त्राण्यगिलत्सर्वाण्यण्डान्याजगरीयथ कुण्ठितास्त्र क्षीणशस्त्रो नष्टसायकसञ्चयः क्षीणशक्ति भमालासो दैत्यराजो नरान्तकः सकालपुरुषस्तस्य पृष्ठ एवालगत्तदा बभ्राम भूतले दैत्यो पश्यत्पृष्ठे तु तं यदा तदा स्वर्गं जगामाशो भयात् तस्य नरान्तकः पुनः पृष्ठे च तं दृष्ट्वा पपात धरणीतले तत्रापि तं ददर्शाथ प्रावेश धरणीतलम् सकालपुरुषकेशे ततो दध्रे नरान्तकम् बिलं विशन्तमुरगं गरुडोते बलं यथ ततो नरान्तकं प्राह पुरुषस्य बलान्वितः क्व गमिष्यसि दृष्टः सन् ममाग्रे त्वं नरान्तक ईश्वरस्य वरान्मत्तो वृत्तदेवर्षि पीडनम् मनुष्याणां च संहारम् अनन्तानामहाखल तव संहरणे दुष्टावतीर्णोऽस्ति विनायकः अहङ्कारं च सकलं त्यक्त्वा तं शरणं व्रज अघाणीते विनश्यन्ति दृष्ट्वा तत्पादपङ्कजम् इत्युक्त्वा तं बलाद्दैत्यम् आनिनाये नरान्तकम् विनायकस्य निकटे दैत्यराजं परं ततः उवाचात प्रणम्यासो स्वामिनं तं विनायकम् भक्षितं सर्वसैन्यं ते आज्ञां प्राप्य महत्तरम् अत्यन्तं क्लेशितोनेन धृत्वैनं त्वां समानयम् मम निद्रास्थलं यच्च श्रमापनुत ये विभो सर्वेषां च सुखायास्य मुक्तिं यच्च विनायक एवं तद्वाक्यमाकर्ण्य तं विभो प्रत्यभाषत मम वक्त्रान्तर्गतस्त्वं निद्रां प्राप्नुहि स्वेच्छया इत्याकर्ण्ये महावाक्यं विनायकमुखोद्गतं तन्मुखं प्रविवेशाथ तद्रूपं समापद्यत यथा गन्धो धराजातस्तत्रैव परिलीयते तथा विनायकाजातस्तत्रैव लयमाप्तवान् य इदं शृणुयाद्भक्त्या महदाख्यानमुत्तमं सर्वान् कामान् अवाप्यात् मुक्तिं च लभते ध्रुवम् सर्वान् कामान् अवाप्यात् मुक्तिं च लभते ध्रुवम् इति श्रीगणेशपुराणे क्रीडाखण्डे
नरान्तकनिग्रहो नामाष्टपञ्चाशत्तमोऽध्यायः।